श्रीकालाश्य महात्म्यम् अद प्रथमोऽध्यायः। श्रीकैलासीदिख्यात श्रीमताम्बूभृताम्बरः श्रीपदी प्रभुकैलेकैः श्रियैर्मुक्तैः च सेवितः श्रीधातीनामभिषेदः श्रीकण्ठप्रदमालयः श्रियोभिहेतो क्षीराब्धे श्रियं चित्वा समुन्नतः जनानां श्रवणादेव जन्ममृत्यो भयावहः सर्वतीर्थसमायुक्तः सर्वदेव नमस्कृतः स्मरणं कीर्तनं वापि कुर्वतां सर्वसिद्धितः तपोबलेन मकता पश्यताम् अभवर्गतः विविधैर्भूतशङ्कातैः परितैः परिरक्षितः विबुधैरभ्यकम्यः सन् विश्वभर्तुर्विना आज्ञया विष्टपत्रविज्ञातो विदुमण्डला पाण्डरः विद्यते पुवितिश्चैस्यां विद्वज्जनमनस्वपि तस्य मध्ये महामेरोर्मध्ये शृङ्गं महत्तरं प्रशस्तमस्ति शिखरं महोमण्डलमण्डितं तदूर्ध्वे भावनेद्यर्थं दर्पणोदरवत्समं व्योमवत्सि विमलीभूतं विशालं भवति स्थलं तभो अन्तरागैकामाद्यैरपरैः परिबन्धिभिः अजेयं तत्सलं भाति मुनीन्द्राणामनो यथा काननैकल्पवृक्षाणां फलपुष्पसमन्वितैः चिन्तामणिमयैः शैलैः कामधेनुव्रजैरपि वयोदधिकृतक्षौत्रशुधामयसरीतवरैः नानारत्नविचित्रैः च कुट्टिमैरधिमञ्जुलैः प्रमदानामन्दिरैः च मेरोशिखरसन्निभैः सूर्यकोटिप्रतीकाशश्चन्द्रकोटिसमप्रभैः विमानैरधिचित्रैः च दिव्यस्त्रीभिः सुशोभितैः राजिते तत्र शिखरे राजते महान् प्रासादस्तेजसां रासेर्दुर्निरीक्षभिनागिनः रत्नप्रदीपवलयैरधितेजस्समन्वितैः प्रासादस्यान्तरे तस्य चतुर्द्वारसुशोभिते नवरत्नमयं पीठं नवशक्तिध्रुवं महत् तन्मध्ये राजते लिङ्गं शिवस्य परमात्मनः श्रीकण्ठपरमेशाख्यं लिङ्गमस्ति चिरन्दनं समकालोदिदान्त शुभ्रांशुनिपया आभया स्वयंभूतं च तल्लिङ्गं बीडिकोपरि मण्डितं पराशक्तिमयं दत्ति परचित्तन्नरूपकम् प्रधानभूतादेवानां ब्रह्मविष्णुभिटौजषः अन्ये देवा च दैत्या च यक्षा किं पुरुषा अभिं विद्याधारश्च विशुद्धा च गन्धर्वा किन्नरा अपि मुनीश्वरा च योगीन्द्रा मुख्यगाद्या अनेकशः पदाब्दये अर्चयन्तीशं मोक्षाय च युगे युगे अर्चयन्ति आत्मलाभाय भोगाय च निरन्तरं स्थावरेण स्वलिङ्गेन मूर्त्या जङ्गमया स्वया भक्तानीशो अनुगृह्णाति जनान् कैलासपर्वते कर्मभूमौ विशेषेषु स्थानेष्वपि न केषु च स्थावरेण स्वलिङ्गेन मूर्त्या तादृशयाभि च पञ्चविंशतिसंज्ञाका मूर्तयः सन्ति शेषितुः कैलासस्थलमुख्येषु लोकानुग्रहकेतवे पूजयन्ति गये लिङ्गं शाम्भवं शक्तितः सकृत् स्थलेषु मूर्तिमुख्येषु भक्त्या चाम्बि अम्बिकया सह ते अधिरुह्य विमानानि दिव्यस्त्रीशोभितानि च
अनुभूय सदा भोगान् अमराणां च दुर्लभान् कैलाशे शङ्करावासे वसन्ति चिरभोगिनः श्रीकण्ठपरमेशाज्ञ ज्योतिर्लिङ्गस्य सन्निधौ कोटियोजनविस्तारे रत्नसम्भविराजिते अग्रे चापि चतुर्दिक्षु वृषभेण विराजितं किङ्किणीतामसंपीतं किङ्किणीरवशोभितं शिववन्निर्मलतरमस्ति तीर्थं महत्तरं शिवानि धातुं सक्तत्वात् वरद्वाद् भावनद्वतः शिवतीर्थमिति प्राहुः समस्तविबुधोत्तमाः